ಸರ್ವಮಂಗಳ ಮಂಗಲ್ಯೆ ಶ್ರೀ ಸರ್ವಾರ್ಥ ಜಾತಕೆ ಶರಣ್ಯೇತ್ರಂಬಕೆ ಗೌರಿ ನರಾಧಿ ನಮೋಸ್ತು ದೇವೀಂ ಭಗವತ ಸ್ವಾಂ ವಿಶ್ವರೂಪ ಪರಮವದಂತೇ ಶಾನೋ ಮಂತ್ರೇಶ ಮೋರ್ಚಂದುಹಾನ ಧೇನುರ್ವಾಕಸ್ಮಾನ ಪನುಷ್ಠದೈತ ದೇವೀ ನಮಃ ಕರ್ಮಫಲೇಷುಷ್ಠಾಂ ಶರಣಮಹಂ ಪ್ರಪದ್ಯೆ ಶುತರಶಿತರಶೇ ನಮಃ
संध्याम हिरण्मयीम लक्ष्मी जातभेदो महावहाम काम महावह जातभेदो लक्ष्मी मनव हवीम यस्याम हिरण्यम प्रभूतम भावोधास्योस्वाने विन्धेजम पुरुषाणहम महादेव्येतविस्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् प्रणो देवी सरस्वती पाठे गर्भागिनी वतीमित्रिगिरवतो मनोः दिवगदपर्वकर्ता सरस्वती पवन देवी च जानाः षद्वाण्डो वाजमुषिदेशिणोः ॐ श्रीमहासरस्वत्यै नमः वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहे तन्नो वाणी प्रचोदयात् प्राधान्यम् प्राधरिन्द्रगुम्भवामहे प्राधमित्रावरुधाः प्रातरश्रिराः प्रातःप्लगम् भूषणम् ब्रह्मणस्पतिम् प्रातःशोमधरुद्रगुम् भुवेव प्रातर्जितम् भगमुद्रगुम् भवेव वयम् पुत्र मदिधेर्योऽभिकर्ताः आर्द्रस्यत्यम् मन्नमानस्वरश्च राजादित्यम् वहम् प्रक्षेप्याः वः प्रणेधर्वसत्यरासो वसेमान् धिय मुदपदधन्नः वः प्रणोजलशगोकिरश्वैव अप्रबन्धवन्धस्याम पुरेदानीम् भगवन्धस्याम उत प्रविद्वमुदपक्षेन्नाः उतो हितामकपञ्चोषध्वजभयम् देवानागुम् शुभतोऽस्यामाम् भगजीववतवागम् वस्तु देवा तेन भयम् भगवन्धस्यामाम् सन्त्वावः सर्वयुज्योऽभिमि तनो भगपुरजेता भवेदा समध्वराजोषो नमन्तदतिग्रावेव सुधदेवताय अर्वादीनम् वधुविधम् पठन्न रथमिवाश्वाः वाजिनमाभगन्तो अश्वावधी भूमधीर्न भृषासो क्षीरवधी रथमुच्चन्तु भद्राः घृतम् दुहना विश्वतप्रवीण यूयम् पादस्वस्ति स्वधानः यो माहे भाहिनकुम् छन्द वधाभागम् च कीर्षद अपाकमग्ने त्वम् कुरु मामग्ने वाहिनम् कुरु ॐ शान्ति शान्ति शान्तिः देवीम् वाजमधनयन्त देवाः ताम् विश्वरूपा पजवो वदन्ते शानो मन्त्रेषु मूर्धन्धुहान धेनुर्वागस्मानुपनुष्ठुतैतो देव्यै नमः शन्धो वादप्पवताम् माधरिष्वा षण्णस्तवदशोर्यः महादिशम् भवन्तु नश्चगुम् रात्रे प्रतिधीयताम् समुषाणोऽभ्यर्थदतमादित्य उधेतुलः शिवाः शन्धमा भव मृधीका सरस्वती माधेव्योमसन्दृशे विधा जीवा त्वदिवा स्वमत्वाः सुमन्थो भूयास्म मा वास्तोस्तस्मह्य वास्तु सभूया ज्योहस्मान्तेष्ठि चिन्तमयम् द्विष्मः प्रतिष्ठाधिप्रतिष्ठावन्धो भूयात्ममा प्रतिष्ठायाः तस्मज्ञप्रतिष्ठः स भूया ध्योऽस्मान्तेष्ठि चिन्तमयम् द्विष्मः आवादमाहि भेषजम् विवादमाहियद्रवः प्रभुम् खगस्वभेदजो देवानाहम् भूतजीयते स्वामौ वासौ वास आसिन्धोरापरावतः दक्षम् मे अन्य आवाधुपराण्यो वा द्विजद्रवः
विदधो वादने गृहे मृतस्य निधिर्हितः ततो नो देहिभिषजम् ततो नो महावह वात आवातु भेषजम् शम्भोर्मयोभोर्नो हृते प्रणायो पुंषि धारिषथे इन्द्रस्य गृहो दिदन्त्वा प्रभत्ये सहुस्ता स्वः सहजन्मेह स्थितीनाम्